अपानाय इदन्नमम ॐ स्वरादित्याय व्यानाय स्वाहा इदमादित्याय व्यानाय इदन्नमम ॐ भूर्भुवस्वरग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा इदमग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्य इदन्नमम ॐ आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्वरो स्वाहा ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामध्यमेधयाग्नि मेधाविनं कुरु स्वाहा ॐ विश्वानि देव सवितर्धुरितानि परासुव यद्भद्रं तन्नः सुव स्वाहा ॐ अग्नेनय सुपताराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जूराणमेनो भूयिष्ठान्ते नमः उक्तिं विधेम स्वाहा ॐ स्तुतामया वरदा वेदमाता प्रचोदयन्तां पावमानि द्विजान्